श्रीमते रामानुजाय नमः। श्रीमते निहमांत महादेशिकाय नमः। श्री पादुहा सहस्रम अधिकार परिग्रह पत्तदिः षष्ठी। अधीष्टे पादुका सामे यस्या साके तपासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम्। अधीष्टे पादुका सामे यस्या साके तपासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम्। मोचितस्थिरचरानयत्नत कोसलाञ्जनपदानुपास्महे येषु कांश्चन बभूव वत्सरान् दैवतं दनुज वैरिपादुका। साम्राज्य सम्पदिव दासजनोचितात्वं रामेण सत्यवचसा भरताय दत्ता। सत्वां निवेश्य शरणावनिभद्रपीठे पृथ्वीं बुभोज बुभुजे च यशो विभूतिम्। भोगान् अनन्यमनसां मणिपादुके त्वं पुष्णासि हन्त भजताम् अनुषङ्गशुद्धान्। तेनैव नूनमभवत् भरतस्य साधोः अप्रार्थितं तदिह राज्यमवर्जनीयम्। रामप्रयाणजनितं व्यपनीय शोकं रत्नासने स्थितवती मणिपादरक्षे। पृथ्वीं निजेन यशसा विहितोत्तरीयाम् एकातपत्रतिलकां भवती वितेने। रामाज्ञया परवती परिगृह्य राज्यं रत्नासनं रघुकुलोचितमाश्रयन्ती। शुद्धां पदावनि पुनर्भवती वितेने स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिम्। पौलस्त्य वीरवदन स्तबकावसानात् पुष्पाणि दण्डकवनेषु अपचेदुमिच्छोः। रक्षादुरं धृतवती मणिपादुके त्वं रामस्य मैथिलसुता सहिते प्रचारे। पादावनी प्रचलचामर बृन्दमध्ये भद्रासनास्तरगता भवती विरेचे। आकीर्ण दिव्यसलिले कटके सुमेरोः अम्बोजिनीव कलहायित हंसयूताम्। मान्ये रघुद्वह पदे मणिपादुके त्वां विन्यस्य विग्रहवतीम् इव राज्यलक्ष्मीम्। आलोलम् अक्षबलयी भरतो जटावान् आलम्ब्य चामरम् अनन्यमनासि शेवे। प्राप्ते दिवं दशरथे भरते विलक्षे पर्याकुलेषु वृषम् उत्तरकोसलेषु। त्वं चेत् उपेक्षितवती क इवा भविष्यद् गोपायितुं गुहसखस्य विभो पदं तत्। भ्रातुर्यदम्बविरहात् भरते विषन्ने दाक्षिण्यमाश्रितवती मणिपादुके त्वम्। आसीत् अशेष जगतां श्रवणामृतं तत् वाचालकाहलसहं विरुद्धं तदा ते। राज्यं तदा दशरथात् अनुरामतः प्राक् बिभ्राणया चरणरक्षिणी पीतकेदम्। तुल्याधिकारभजनेन बभूव धन्यो वंशस्त्वया अम्बमनुवंश महीपतीनाम्।
वर्षाणि तानि वृषलो न तपांसि तेपे बालो न कश्चिदपि वशं जगाम राजेतवाम्बरगुपुङ्गव पादरक्षे नैवापरं प्रतिविधेयम् अभूत् प्रसक्तम् विश्वं त्वदाश्रितपदाम्बुज सम्भवायाम् यस्यां प्रतिष्ठितमिदं मणिपादरक्षे आसीदनन्यशरणा समये यतावत् सापि त्वया वसुमती विहितप्रतिष्ठा त्रायेण रामविरह व्यतिता तदानीम् उत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः तामेव देवी ननु जीवयितुं जलाद्राम् अङ्गीचकार भवति भरतोपनीताम् वीरव्रतप्रणयिनी प्रथमे रघूनां प्राप्ते चिराय भरते व्रतमासिधारम् त्यक्त्वा पदावनि तदा विविधान् विहारान् एकासिकावृतमपूर्वम् अवर्तयस्त्वम् काहुस्तपादविरह प्रतिपन्नमौनाम् निष्पन्दतामुपगताम् मणिपादरक्षे आश्वासयन्निव मुहुर्भरतस्तदानीम् शीतैरवीजयत चामरमारुतैस्त्वाम् यत्र क्वचिद् विहरतोऽपि पदारविन्दम् रक्ष्यं मया रघुपतेर् इति भावयन्त्या निःशेषमेव सहसा मणिपादरक्षे निष्कण्टकं जगदिदं विददे भवत्या रामं त्वया विरहितं भरतं च तेन त्रातुं पदावनि तदा यतभूत् प्रतीतम् रामानुजस्य तव चाम्ब जगत्समस्तं जागर्ति तेन खलु जागरणव्रतेन अन्तःपुरे परिजनैः समयोपयातैः अभ्यर्चिता भवसीया विनयोपपन्नैः सा कोसलेश्वर पदावनि भूपतीनां सङ्घट्टनं मकुटपङ्क्तिभिर् अन्वभूस्त्वम्।